अस्यां संस्कृत ईपीजी पाठशालायां भवतां स्वागतम्। अहमस्मि डॉक्टर सुदर्शनन् सुन्दरराजः। नवदेहलीस्थ श्री लाल बहदूर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य मानित विश्वविद्यालयस्य दर्शनसंकायान्तर्गत विशिष्टाद्वैत वेदान्त विभागस्य सहायकाचार्यः। अद्य वयं पाठशालायां बौद्धदर्शनमधिकृत्य अध्ययनं करिष्यामः। गतपाठे अस्माभिः चार्वाकदर्शनमधिकृत्य अध्ययनं कृतमासीत्। अद्य तावत् बौद्धदर्शनस्य अध्ययनमुखेन बुद्धस्य परिचयः, बौद्धसाहित्यिकग्रन्थानां परिचयः, आर्यसत्यानां विषये अध्ययनम् एवं त्रिरत्नं यदुच्यते तेषां विषये अध्ययनं च अस्माभिः क्रियते। आदौ तावत् बौद्धसमयः कथं विकासङ्गतः इति विषये अस्माभिः द्रष्टव्यः। भारते तावत् सर्वसमयेषु बौद्धसमयः महान्तं विकासङ्गतः। अस्य समयस्य प्रसृतिः तदानीन्तनशासकैः बहुधा कृता वर्तते। बौद्धदार्शनिक आचारादिप्रणालीः दुःखाप्लावितजगति मोमुह्यमानस्य निस्तार्यमानप्लवत्वकार्यं सम्पादयति स्म। जनाः प्राप्तदुःखस्य प्रतिषेधाय आप्तसुखस्य स्थिरसम्पत्तेः च स्वभावतः प्रवर्तन्ते। रागद्वेषादि नानाविधपाशग्रन्थेः विमोचनाय कश्चिदाप्तः दयालुः काले काले अवतर्यमानः एव मनुष्यकुलस्यैव तारकः इव इतिहासेषु जोगुष्यमान एव स्वयोगदानैः भाविकालमानवानामपि स्वकृतिभिः आकृष्यमान एव कीर्त्या चिरञ्जीवित्वम् आपद्यमानः समयप्रवर्तनाचार्यत्वेन जनैः आराध्यते। एवं हि नानासिद्धान्तवादेषु गौतमबुद्धोपदिष्टधर्ममार्गाः कालक्रमेण महान्तं सिद्धान्तवेषं समुपपद्य प्राधान्येन साक्षात् तच्छिष्यैरपि गृहीतः चतुर्धात्वं प्राप्नोत्। अत एव बौद्धदर्शनस्य सौत्रान्तिकवैभाषिकादि सिद्धान्तभेदाः अद्यापि अस्माभिः अनुभूयन्ते। गौतमबुद्धस्य जन्म ईशापूर्व 600 वर्षेभ्यः पूर्वं कपिलवस्तोः समीपे लुम्बिनी नामक उद्याने वैशाखशुक्लपूर्णिमायां दिने शाक्यवंशे बभूव। लुम्बिनी स्थलं वर्तमानसमये नेपालराज्ये भारतस्य समीपे च वर्तते। शुद्धोदनमहामाये पितरौ अस्य स्तः। जननी च अस्य जन्मतः सप्तमे एव दिने दिवङ्गता इति अस्माभिः ज्ञायते। बाल्यनामस्य सिद्धार्थः गौतमः इति। यशोधरनाम्न्याः राजकन्यया सह सिद्धार्थस्य काले विवाहः जातः। सिद्धार्थस्य राहुल इति पुत्रोऽपि बभूव। एकदा सिद्धार्थः रथमारुह्य विहरन् मार्गे जराजीर्णं व्यक्तिमद्राक्षत्। एवं तदनन्तरकाले व्याधिपीडितं तदनु मृतं ततः सन्यासिनम् इति क्रमेण लोकसत्यदर्शनेन चिन्तामग्नः बभूव। तत्परिणाम एव संसारस्य दुःखप्रसृतत्वं क्षणभङ्गुरत्वम् अनिश्चितत्वादिकं सिद्धार्थे सम्यक् विकसन् तं वैराग्यसम्पन्नम् अकरोत्। वैराग्येनैव सिद्धार्थः भौतिकसुखस्य समग्रस्य परित्यागेन जीवनस्य वस्तुसत्यान्वेषणाय महा अभिनिष्क्रमणमार्गे प्रावर्तत। अरण्ये तपज्जीवनं यापयति स्म। कदाचित् सिद्धार्थः भिक्षुभिः सह भ्रममाणः तपःकरणयोग्यं शान्तमेकान्तम् उर्बलाक्षेत्रम् अगच्छत्। तत्र आत्मशान्तये कठोरनियमान् पालयन् शारीरिकदुःखान् सहन् तपः अचरत्। सः 6 वर्ष कठिनपरिश्रमेण अपि आत्मशान्तिं न लब्धवान्। अथापि स्वप्रयत्नम् अनुवर्तयन् बोधगयायां क्षेत्रे बोधिवृक्षमूले आसीनः दृढप्रतिज्ञः एव सः अतिष्ठत्। प्रतिज्ञा च बोधिज्ञानप्राप्तिमन्तरा ततः आसनात् अनुत्थानमेव। 7 सप्ताहकाले व्यतीते स्वप्रतिज्ञाबलेन सिद्धार्थः संबोधिज्ञानयुतः ज्ञातचतुरार्यसत्यानि बुद्धनामव्यवहारवाक् बभूव। स्वार्जितस्य ज्ञानस्य लोककल्याणकरणाय तेन धर्मोपदेशाय च गौतमबुद्धः बहुप्रदेशान् अगच्छत्। सारनाथं स्थलं प्राप्य तत्र 5 भिक्षून् स्वशिष्यत्वेन स्वीकृत्य तेभ्यः उर्बलाक्षेत्रे धर्मचक्रप्रवर्तनमुपदेशं सर्वप्रथमम् अकरोत्। शिष्येषु सारिपुत्तः, मोद्गलायनः, अस्साजी, उपाली, काश्यपप्रमुखाः मुख्याः प्रसिद्धाश्च अभवन्। सुभट्टश्च अन्तिमः शिष्यः अभवत्। धर्मप्रचारस्य 40 वर्षे अतीते अर्थात् 80तमे वर्षे बुद्धः स्वदेहम् उत्सृज्य परिनिर्वाणम् अवाप।
अन्तिमकालेऽपि तत्रोपस्थितान् सर्वान् क्षणभङ्गुरत्वज्ञानम् अवगमयन् स्मारयन् पुरुषार्थेन सह मोक्षमार्गस्य प्राशस्त्यकरणप्रेरणाञ्च उपदिदेश। बुद्धस्य सर्वोऽप्युपदेशः स्वानुभवस्यैव सत्यस्य परिणामः। जागतिकदुःखस्य समूलोच्छेदनाय गौतमबुद्धेन 4 आर्यसत्यानि नवनीतवत् महत्परिश्रमेण सर्वजीवकल्याणाय च प्रसादितानि। अद्यापि तद्दर्शननिष्ठान् सन्मार्गे प्रवर्तयन् वैश्विकयोगदानं बहुधा कुर्वन्ति। इदानीं बौद्धसाहित्यविषये अस्माभिः अध्ययनं क्रियते। तत्र गौतमबुद्धः यद्यपि स्वोपदेशान् सर्वानपि शिष्येभ्यः एव साक्षात् अदात्, तथापि तस्य यः उपदेशक्रमः भवति सः मौखिकः एव आसीत्। प्रारम्भे तदनुगृहीता ये विद्वांसः शिष्याश्च तेनैव क्रमेण लोकेभ्यः सः तम् उपदेशम् अनुजग्राह। काले च बुद्धस्य ये अनुग्रह उपदेशाः वचांसि च ते तावत् त्रिपिटकनाम्ना ग्रन्थेन शिष्यैः ग्रथिताः। तत्र सुत्तपिटक, विनयपिटक, अभिधम्मपिटक इति त्रयमाहित्य त्रिपिटसम्यकं स्वरूपं धत्ते। भाषा च त्रिपिटकस्य तावत् पाली भवति। इदानीं सुत्तपिटकं नाम किम् इति अध्ययनं क्रियते। तत्र 5 भागैः निकायसम्यकैः अयं विभक्तः ग्रन्थः सुत्तपिटकः। येषु निकायेषु महात्मनः बुद्धेशस्य यानि उपदेशाः सन्ति तेषां संवादरूपेण ग्रथनं वर्तते। 5 निकायाश्च एते भवन्ति: दीर्घनिकायः, मज्जिमनिकायः, संयुत्तनिकायः, अंगुत्तरनिकायः, खुद्धनिकायश्च। तत्र दीर्घनिकाये गौतमबुद्धस्य दीर्घभाषणानि संगृहीतानि सन्ति। अस्मिन् 34 सुत्तविभागः विद्यते। सुत्तसम्यकेषु आर्यसत्यानि, मध्यममार्गः, प्रतीत्यसमुत्पादः, बौद्धनीतिः, शीलं, सदाचारः इत्येवमादीनां विषयप्रस्तुतयः वर्तन्ते। मज्जिमनिकाये गौतमबुद्धस्य मध्यमश्रेणी अर्थात् सामान्यजनैः अपि अवगम्यमानाः ये उपदेशाः ते संगृहीताः सन्ति। निकायेऽस्मिन् 250 सुत्तविभागः विद्यते। विविधसंवादाः उपदेशाश्च अन्तर्निहिताः अत्र सन्ति इति विशेषः। संयुत्तनिकाये गौतमबुद्धस्य संयुक्तभाषणानि संगृहीतानि सन्ति। धम्मचक्रप्रवर्तनसुत्त इति प्रसिद्धधर्मचक्रप्रवर्तनसूक्तमप्यस्मिन् निकाये एव वर्तते। 11 विभागैः विभक्तां गुत्तरनिकायः 300 सुत्तसम्यकैः संकलितः वर्तते। अत्रत्य विभागः निपातशब्देन व्यवह्रियते। येषु निपातेषु बौद्धधर्मसिद्धान्ताः संख्याक्रमेण सुनिरूपिताः सन्ति। कुद्दकनिकाये 15 प्रकरणैः लघुखण्डानां संकलनं विद्यते। तानि प्रकरणानि इमानि भवन्ति: यथा कुद्दकपाठः, धम्मपद, उदान, इतिवृत्तक, सुत्तनिपात, विमानववत्तु, पेतवत्तु, थेरागाथा, थेरीगाथा, जातकनिर्देश, पटिसम्मदामग्ग, अपादान, बुद्धवंश, चर्यापिटकरूपाणि भवन्ति। इदानीं धम्मपदे महात्मा बुद्धस्य ये उपदेशाः आसन् ते तावत् आत्मघातायां संगृहीताः सन्ति। एवमेव थेरागाथायां, थेरीगाथायां च स्थविरादीनां ये तावत् मोक्षसम्बन्धि सन्ति तेषां समाकलनं कृतं वर्तते। संगीतकाव्यकलारतानामपि अयं ग्रन्थः अमूल्यनिधिः भवति। जातकप्रकरणे बुद्धस्य जन्मान्तरसम्बन्धिगाथाः सन्ति संकलिताः सन्ति। लोकेपि एतद्गाथानां महत्प्रचारः दृष्टिगोचरः। विनयपिटके तावत् बुद्धधर्मानुयायिनां भिक्षूणां संयम आचारादिनियमाः संगृहीताः सन्ति। अत्र सुत्तविभङ्ग, खण्डक, परिवारश्चेति विभागाः सन्ति। सुत्तविभङ्गविभागश्च पुनः महाविभङ्ग, भिक्षुणीविभङ्गश्चेति उपविभागाभ्यां विभजितः वर्तते। खण्डकः अपि द्विविभजितः, महावग्ग, चुल्लवग्ग इति नाम्ना। इदानीम् अभिधम्मपिटकविषये अध्ययनं कुर्मः। अभिधम्मपिटके तावत् दार्शनिकतत्त्वानां, विचाराणाम्, अध्यात्मविद्यानां बाहुल्येन प्रतिपादनं विद्यते। आदिपिटकद्वयप्रतिपादितार्थेभ्यः अधिकतया आध्यात्मिकविद्याप्रतिपादनेन
वैशिष्ट्यमस्य महदेव वर्तते। अत्र सप्तविभागाः सन्ति। ते तावत् धम्मसङ्गणी, विभङ्ग, कथावस्तु, पुग्गलञ्पञ्यमति, धातु, यमक, पट्टान इति। स्थविरवादस्य सिद्धान्तानाम् अपि अत्र प्रतिपादनं वर्तते। त्रिपिटकेभ्यः इव पालीभाषया बहवः पिटकग्रन्थाः कालान्तरे रचिताः। ते तावत् अनुपिटकसंज्ञया व्यवहृताः भवन्ति। यथा मिलिञ्जपिञ्ञ, विशुद्धिमग्ग, अट्टकथाये, सुत्तसङ्ग्रह, अभिधम्मत्तसङ्ग्रहप्रभृतयो ये ग्रन्थाः भवन्ति ते तावत् अनुपिटकसंज्ञया प्रसिद्धाः भवन्ति। इदानीं मिलिन्दपिञ्ञग्रन्थस्य विषये अध्ययनं कुर्मः। तत्र मिलिन्दपिञ्ञः अर्थात् मिलिन्दप्रश्नः इत्यपि उच्यते। अयं ग्रन्थः पालीसाहित्येषु प्रशस्यते। अत्र प्रसिद्धनैयायिकस्य नागेशस्य यूनानीराज्ञः मिनान्दरनामवतश्च जातशास्त्रार्थसंवादस्य सङ्ग्रहः विद्यते। यूनानीराज्ञा बहवो बौद्धदर्शनविदः शास्त्रार्थे पराजिताः, किन्तु नागेशं पराजेतुम् अशक्तः तद्बुद्धिप्रभावाकृष्टः तम् अनुजिज्ञासन् स्व अज्ञान अपोहकबहो प्रश्नस्य उत्तरं लब्धं। तत्र मिलिन्दप्रश्नग्रन्थः साहित्यिक-दार्शनिकदृष्ट्या सह ऐतिहासिकदृष्ट्यापि महान् परिलक्ष्यते। विशुद्धमग्ग अयं ग्रन्थः केनचित् बौद्धधर्मावलम्बी ब्राह्मणेन रचितः इति विदुषां मतिः। बुद्धघोषेणापि अस्योपरि टीका कृता विद्यते। एवमेव सर्वेपि अनुपिटकग्रन्थाः बौद्धदर्शनस्य अध्येतृभ्यः महान्तम् अभिनिवेशं कुर्वाणाः प्रसिद्धाश्च सन्ति। अनुपिटकग्रन्थ प्रसिद्धसममेव प्रसिद्धिमन्तः अन्येपि ग्रन्थाः सन्ति। दार्शनिकदृष्ट्यपेक्षया अत्र ऐतिहासिकदृष्टिः तावत् प्रबला दृष्टिगोचरा वर्तते। ते ग्रन्थाः भवन्ति वंशग्रन्थाः इति। वंशग्रन्थनाम्ना ते तावत् प्रसिद्धाः सन्ति। प्रायः अत्र पौराणिकशैल्येव विषयप्रतिपादनं विद्यते। प्रसिद्धाश्च ते वंशग्रन्थाः भवन्ति। दीपवंश, महावंश, चूलिवंशप्रमुखाः ग्रन्थाः। एतेपि पालीभाषया एव रचिताः सन्ति। एतावता तावत् बौद्धसाहित्यिकग्रन्थानां विषये अस्माभिः अध्ययनं कृतम्। इदानीं बौद्धस्य सिद्धान्तेषु यानि आर्यसत्यानि भवन्ति तेषां विषये अस्माभिः अध्ययनं क्रियते। तत्र आर्यसत्यानि विषये उच्यते। यथा तावत् अन्यदर्शनेषु दृष्टः यः क्रमः तदपेक्षया नूतनक्रमः एव बुद्धोपदेशेषु प्राप्यते इति वक्तुं शक्यते। प्रायः सर्वाणि दर्शनानि आत्म, परमात्म, परलोकादि विविधवस्तु यानि जातानि भवन्ति तत्स्वरूपाणि च युक्तितर्कैः समर्थयन्ति। किन्तु बुद्धः तम् अर्थजातम् अविचरन् चतुर्णाम् आर्यसत्यानाम् एव उपदेशम् अकरोत्। अत्र युक्तिस्तु यद्वस्तु प्रत्यक्षात् सुदूरम् अज्ञेयं प्रबलप्रमाण असकृतं तद्विचारपति नानेयम्। कुतः तस्य व्यर्थस्वरूपत्वमेव अस्माभिः मन्तव्यं भवति। अत एव प्रायः ये बौद्धाः भवन्ति ते तावत् चिन्तने सुदूरस्थितानां प्रश्नानाम् उत्तरदानापेक्षया वरं लौकिकदुःख अपनोदनम् इति तेषु निवारणाय प्रयतन्ते। बुद्धस्य लोके रोगत्व, जरात्व, मृत्युत्व, शोकत्वादि दर्शनमेव तं लौकिक अर्थेभ्यः विरागयन् आर्यसत्यज्ञानाय अभिनुदते स्म। तपसा दृष्टानि आर्यसत्यानि चतुस्सङ्ख्याकानि तानि दुःख, दुःखसमुदय, दुःखनिरोध, दुःखनिरोधोपायरूपाणि भवन्ति आर्यसत्यानि। चतुरार्यसत्यानाम् अनभिज्ञानमेव अविद्या इति बुद्धः मेने। आर्यसत्यज्ञान अनभिज्ञतैव तद्वतः संसारचक्रे भयावहे जन्मजरामरणादिप्रपूरिते भ्रामयति भीषयति च। आर्यसत्यज्ञानवन्तश्च अस्मात् चक्रात् प्रमुच्यन्ते। आर्यसत्यानां प्रतिपादनक्रमः चिकित्साशास्त्रप्रतिपादनपद्धत्या सह मिलति। तथा च चिकित्साशास्त्रेषु रोग, रोगकारण, रोगनाश, रोगनिवृत्तिरिति क्रमः आदृतः। तदनुरूपः क्रमः अत्र परिलक्ष्यते इति विशेषः। रोगनाशस्य अर्थात् आरोग्यस्य
रोगनिवृत्तेश्च भैषज्यरूपस्य यथा लोके देहस्वास्थ्यजनकत्वं दृष्टिगोचरं तथैव चतुरार्यसत्यज्ञानं समूलदुःखस्यापि उच्छेदकं भवति। संसारस्य सर्वस्यापि दुःखस्वरूपत्वात् सर्वं दुःखम् इति प्रथमम् आर्यसत्यं। सर्वस्यापि दुःखस्य हेतुः अपि संसारः इत्यतः अयं दुःखसमुदयः। समग्र दुःखेभ्यः विमुक्तिः दुःखनिरोधः। दुःखनिरोध एव मोक्षनिर्वाणादिशब्दार्थः भवति। तस्य मोक्षस्य प्राप्तये सम्यक् दर्शनप्रभृतीनि कारणानि भवन्ति। तानि दुःखनिरोधमार्गाः अर्थात् मोक्षमार्गाः कथ्यन्ते। औषधिसेवनस्य रोग अपसरणपूर्वक स्वास्थ्यजनकतावत् सम्यक् दर्शनादीनां दुःखनिरोधमार्गाणाम् अनुष्ठानेन निर्वाणरूपस्वास्थ्यसिद्धिः इत्यतः एव हेतोः एतदर्थोपदेष्टा महात्मा बुद्धः महाभिषक् इति विद्वद्भिः बिरुदा अलङ्क्रियते। इदानीं दुःखस्य विषये अध्ययनं कुर्मः। बुद्धेन तावत् जगतः दुःखमयता वीक्षणेन दुःखस्यैव आर्यसत्यकोटौ प्राथम्यं प्रदत्तं वर्तते। समग्रस्य जीवनस्य दुःखमयत्वम् अनेकदा अस्माभिः अपि पर्यवीक्षितुं शक्यते। यथा जन्म, रोग, जरा, मृत्यु, अप्रियसंयोग, प्रियवियोगादयः ये भवन्ति ते सर्वेपि प्रतिपदं जीवने अनुभूयमानाः दुःखान्येव। रूप, वेदन, संसार, संस्कार, विज्ञानानि पंचस्कन्धसमूहोऽपि दुःखान्येव भवन्ति। जगद् अनित्यत्वं, मृत्योः अपरित्याज्यादिकमपि दुःखाख्य आर्यसत्यस्यैव ज्ञापकानि सन्ति। प्रत्येकं जीवतः संसारजं दुःखं तस्मात् निःसृतानि यानि अश्रूणि जन्मजन्मान्तरमहायोगेन प्रत्यक्षदृष्टात् समुद्रादपि नूनमेव महत्स्वरूपम् आधत्ते इति बुद्धस्य सत्यमेकम् इति अस्माभिः ज्ञातव्यं भवति। प्रायः सर्वाण्यपि दर्शनानि जगतः दुःखमयत्वस्वीकरणे सामरस्यम् आवहन्ति। एवमेव दुःखं न कस्यचिदपि सख्यम् अनुभूयते। स्वभावतः सर्वस्यापि प्रवृत्तिः तस्य दुःखस्य तिरस्करणाय एव भवति। लोकसिद्धमिदं दुःखस्य हेयत्वम्। आर्यसत्यज्ञानेन दुःखप्रच्युति गत्यन्तरा दुःखाभासेषु अर्थात् अल्पदुःखेषु अल्पसुखेषु स्वं परिमञ्जन् लोकः भ्राम्यति। दुःखनाशाय प्रवृत्ते अस्मिन् यत्ने स्वाश्रितस्य यथा तावत् योद्धृकौशलम् अभिवर्धयन् दर्शनमिदम् अन्यदर्शनेभ्यः व्यवहारानुगुणं बोधयच्च दुःखस्य आर्यसत्यस्य सम्यक् ज्ञापने समर्थम् इति अस्माभिः वक्तुं शक्यते। दुःखसमुदयः द्वितीय आर्यसत्यत्वेन अस्य स्थितिः भवति। समुदयः नाम हेत्वर्थः इति स्वीकर्तुं शक्यते। दुःखस्य कारणम् इत्यर्थः। दुःखस्य समुदयः कस्मात् इति जिज्ञासायां बुद्धः तृष्णायां तं परिवासयति। प्रायः तृष्णा त्रिविधा विभज्यते। कामतृष्णा, भवतृष्णा, विभवतृष्णा चेति। दुःखस्य समुदयः अविद्या भवति। आविद्यिकशक्त्यैव संसारकार्यं बहुशृङ्खलाबद्धं प्रवर्तते। अयं कार्यकारणभावः प्रतीत्यसमुत्पाद इति वक्तुं शक्यते। एवं तर्हि प्रतीत्यसमुत्पादः नाम कः? कारणमन्तरा न कस्यचिदपि कार्यस्य अस्तित्वम् एव अस्ति इति बुद्धध्रुवमतिः इति बौद्धसिद्धान्तः। सर्वस्य कार्यस्य उत्पत्तिः कारणादेव भवति इति दृष्टिगोचरा। कारणमेव कार्यरूपतामेति सर्वास्तिवादिनः कारणस्य नाशं तावत् नानुमन्वते। अपि कारणं स्ववर्तमानावस्थां परित्यजत् कार्यरूपावस्थायां स्वं व्याकरोति। व्यवहारदिशा तु नामैव परिवर्तते न तु वस्तुनः नाशः। मृद्घटयोः कारणकार्ययोः अत्र उदाहरणं स्पष्टार्थदमेव भवति। बौद्धदर्शनं जगतः नैरन्तर्येण परिवर्तनशीलत्वम् एव समर्थयति। सदैव जगतः संसरत्वेन वस्तूनाम् आविर्भावतिरोभावादिकं स्वाभाविकं। सर्ववस्तूनाम् उत्पत्तिनाशादिकं प्रतिक्षणं भवति। अनेन जगतः नैकस्वभाव्यमेव तत्र फलितं भवति। तानि कारणानि
द्वादशनिदानैः परम्परया निगद्यन्ते। यथा तावत् अविद्या, संस्कार, विज्ञान, नामरूप, षडायतन, स्पर्श, वेदना, तृष्णा, उपादान, भवजातिमरणानि द्वादशनिदानानि भवन्ति। तत्र जातिर्नाम पुनर्जन्म। चक्षुश्रोत्र नासिका रसना त्वक् मनांसि एव तत्र षडायतनं कथ्यन्ते। अविद्या संस्कारस्य उत्पत्तिः, संस्कारेण विज्ञानस्य इति क्रमेण मरणान्तं सर्वम् उत्तरोत्तरम् उत्पादयति। एवमेव अविद्यायाः नाशे संस्कारः नश्यति, संस्कारनाशेन विज्ञाननाशः इत्येवं क्रमेण जातिनाशेन मरणान्तानि सर्वाण्यपि दुःखानि नश्यन्ति। अविद्यैव समस्तदुःखानां हेतुः अर्थात् जननी। अविद्यानाशः क्रमेण स्वयं सर्वस्यापि दुःखस्य प्रणाशकः भवति। अयमेव प्रतीत्यसमुत्पादः इति उच्यते। नामान्तरेण भवचक्र इत्यपि अस्य कथनं भवति। प्रतीत्यसमुत्पादस्य सम्बन्धः त्रिषु कालेष्वपि समन्वेति। भवचक्रस्य कारणपरम्परा सरणिः त्रिकालानुगुणं विभज्यापि अस्माभिः अवगन्तुं शक्यते। तत्र अविद्या नाम का इति ज्ञातव्य। अविद्या नाम अज्ञानं, तत्स्वभावश्च क्षणिकत्व स्थैर्यज्ञापनं भवति। अनित्यत्वस्य नित्यत्वरूपणम्, अनात्मनः आत्मत्वभावादि नानाभावयुतं भवति। अविद्यया जन्मान्तरकृतकर्मणां शुभाशुभानां संस्कारः भवति। अयं संस्कारः विज्ञानम् अर्थात् चेतनां जनयति। विज्ञानेन नामरूपे जायेते, नामरूपजनने विज्ञानम् अवश्यमेव अपेक्षितम् एव भवति। नामरूपात् षडायतनस्य उत्पत्तिः, तेन स्पर्शः जायते। स्पर्शः तावत् इन्द्रियार्थसन्निकर्षरूपः भवति। इन्द्रियार्थसन्निकर्षरूपेण स्पर्शेन वेदना जायते, वेदनया तृष्णा जायते। तृष्णैव समग्रस्यापि दुःखस्यापि साक्षात् जनिका इति वक्तुं शक्यते। तृष्णायुतस्य प्रतीत्यसमुत्पादः अर्थात् भवचक्रं तावत् अनुवर्तते एव। तृष्णया उपादानं जायते। उपादानं नाम आसक्तिः। आसक्तिश्च बन्धहेतुः, तेन भवोत्पत्तिः, भवेन पुनर्जन्म, जन्मनः जरा, जरया मृतिः, मृत्या शोकः, शोकेन भयम् इत्येवं प्रकारेण दुःखानि जायन्ते इति वक्तुं शक्यते। द्वादशनिदानशृङ्खलायाश्च प्रणाशः अविद्यानाशादारभ्य सकलदुःखनिवृत्तिहेतुः भवति। इदानीं दुःखनिरोधविषये अध्ययनं कुर्मः। दुःखनिरोधः तृतीयम् आर्यसत्यं भवति। अयमेव निर्वाणमोक्षादिशब्दैः अपि तत्र बौद्धैः व्यवह्रियते। सकलदुःखकारणानां विनाश एव दुःखनिरोधः इति वक्तुं शक्यते। निरुपसर्गक वाधातोः ल्युटि निर्वाणशब्दस्य निष्पत्तिः। को अर्थः तस्य इति चेत् निर्वपणम् अर्थः इति वक्तुं शक्यते। निर्वपणं नाम किं चेत् अत्र निर्वपणस्य अर्थः भवति नाशः। कस्य नाशः इति चेत् आत्यन्तिकसकलदुःखनिवृत्तिनाशः एव अत्र अभिप्रेतः। तत्र निर्वाणस्तु संसारदशायामपि आप्तुं शक्यते जीवन्मुक्तिस्वरूपेण। जीवन्मुक्तावस्थायाः रागद्वेषादीनां दुर्गुणानां विजयस्वरूपत्वात् कर्मबन्धनं स्वतः एव नश्यति। यतोहि रागादिभ्यः अनासक्तिकृतकर्मणः जन्मान्तरकल्पनं न भवति। यथा लोके तावत् अस्माभिः द्रष्टुं शक्यते, बीजे तावत् वृक्षोत्पादकत्वम् अंकुरादि उत्पादनक्षमत्वं न दृश्यते, तद्वदेव अत्रापि। अयमेव अत्र विशेषः वक्तुं शक्यते यत् अर्हत्तावत् जीवन्मुक्तावस्थायां कार्यं कुर्वाण एव तिष्ठति, न निष्क्रियस्थितिं प्राप्नोति। जीवन्मुक्तपरमनिर्माणप्राप्तवतः अयमेव भेदः यत् जीवन्मुक्तः शरीरं धरन्नपि कर्मफलेभ्यः निर्लिप्तः तिष्ठति। परमनिर्वृत्तिः तावत् षडायतनस्य परित्यागेन जायमानं निर्वाणमेव इति वक्तुं शक्यते। इदानीं दुःखनिरोधस्य ये मार्गाः भवन्ति तेषां विषये अध्ययनं कुर्मः। इदं तावत् तुरीयम् आर्यसत्यं भवति।
दुःखनिरोधमार्गः। मार्गः नाम उपायः। मार्गाश्च अत्र अष्टाङ्गाः निर्वाणस्य प्राप्तिहेतवः इति महात्मना बुद्धेन उपदिष्टाः सन्ति। ते च अङ्गाः भवन्ति सम्यक् दृष्टिः, सम्यक् संकल्पः, सम्यक् वाक्, सम्यक् कर्म, सम्यक् जीविका, सम्यक् व्यायामः, सम्यक् स्मृतिः एवं सम्यक् समाधिश्च। सम्यक् दृष्टिः नाम का चेत् समीचीना दृष्टिः एव सम्यक् दृष्टिः। समीचीनत्वं नाम किम् इति चेत् वस्तुनः यथावस्थितत्व एव तत्र सम्यक्त्वम् इति वक्तुं शक्यते। तथा च अनात्मनः आत्मबुद्धिः, अनित्येषु नित्यत्वबुद्धिः इत्यादि सर्वाः अपि अज्ञानजाः भ्रमदृष्टयः भवन्ति। भ्रमदृष्टिः तावत् भवचक्रप्रवर्तिनी भवति। अतः सा समूला अपि उच्छेद्या भवति। समूलोच्छेदनं कथम् इति चेत् सम्यक् दृष्ट्ये इति सम्यक् दृष्टिः अस्माभिः सर्वैरपि सम्पादनीया भवति। एवं द्वितीयः भवति सम्यक् संकल्पः। सम्यक् संकल्पः नाम विषयवस्तुषु अनासक्ति, हिंसादि अकरणम् एवं हेयकर्मणां परित्यागेन शुभकर्मणाम् अनुष्ठानादि रूपः प्रतिज्ञाविशेषः इति वक्तुं शक्यते। सम्यक् वाक् तृतीयः भवति। सम्यक् वाक् नाम प्रियहितसत्यादि साधुवाक्यानाम् उच्चारणमेव सम्यक् वाक्त्वं भवति। सत्सङ्कल्पवतः स्वयमेव सम्यक् वाक् अनुवर्तेत। असत्यकथनादि सर्व असाधु प्रयोगानां वर्जनपुरस्सरं शुभवचसाम् अनुकीर्तने प्रवृत्तिकरणम् अस्य अङ्गस्य सारः भवति। इदानीं सम्यक् कर्म विषये अध्ययनं कुर्मः। सम्यक् कर्म नाम किं चेत् सम्यक् संकल्पवतः यथा सम्यक् वाक्त्वं सिद्ध्यति तथैव सम्यक् कर्मकर्तृत्वमपि सिद्ध्यति। एवमेव सम्यक् संकल्पेन मनसा आचर्यमान एव सम्यक् वाक्त्वेन वाण्या आचर्यमान इव कर्मणापि सम्यक्त्वमेव करणीयमिति तात्पर्यम्। यथा तावत् भूतेषु दया, अचौर्यम्, अद्रौह्यम् इत्यादि सर्वमपि शुभकर्मरूपं सम्यक् कर्मस्वरूपं भवति। सम्यक् जीविका अर्थात् चल कपट वञ्चनादिरहित पवित्रसम्पादनरूपा या जीविका भवति सा सम्यक् जीविका भवति। छलकपटानि सर्वाण्यपि हेयानि, अत एव सर्वाण्यपि तानि त्याज्यानि भवन्ति। मधु, मांस आदि यानि वस्तूनि भवन्ति तेषां व्यापारद्वारा या जनिता या जीविका भवति सा मिथ्याजीविका इति वक्तुं शक्यते। तां परित्यज्य निर्वाणेच्छुना तावत् सम्यक् जीविका सम्पादनीया इति अस्य अङ्गस्य सारः। सम्यक् व्यायामः, सम्यक् पुरुषार्थः प्रयत्नः वा व्यायामः इति वक्तुं शक्यते। सम्यक् व्यायामश्च मनसः, वाण्याः, शरीरस्येति सर्वस्यापि भवति। दुर्भावनव्यवहारादि सर्वपरित्यागेन सद्विचारस्य, सदुक्तेः, सद्व्यवहारस्य च अभ्यासः एव सम्यक् व्यायामः इति वक्तुं शक्यते। सम्यक् स्मृतिः, स्मृतिः नाम स्मरणं। स्मरणं तावत् अत्र तावत् यथार्थम् अभिप्रेतं वर्तते। अर्थात् यथार्थं यत् स्मरणं भवति तदेव अत्र स्मृतिः। भूतेभ्यः शरीरस्य उत्पत्तिः शरीरस्य रक्त, मज्जा, मांस, अस्थि, मलमूत्र आदि पूरितत्वेन अशुभास्पदत्वम् इति स्मृतिः या भवति सा समीचीना स्मृतिः। आर्यसत्यस्य स्मरणमपि सम्यक् स्मृतिरेव। अन्तिमः भवति सम्यक् समाधिः। पूर्वोक्तेषु अङ्गेषु पारङ्गतः सम्यक् समाधौ प्रविशति। समाधिश्च चतुरवस्थासु विभज्यते। प्रथमावस्था आनन्दस्य स्थितिः, अत्र वैराग्येन सह शान्तेः अपि अनुभवः जायते। द्वितीयायाम् अवस्थायां तेन सह मनसः स्थिरता जायते। तृतीयायाम् उदासीनतायाः समतायाश्च अनुभवः जायते। साम्यावस्थायाम् अस्यां भौतिकसुखम् अपि अनुवर्तते। एवं तुरीयावस्थायां चित्तस्य समग्रस्यापि प्रवृत्तयः तावत् प्रलीयन्ते।
पूर्णशान्तिः अत्र भवति। अत्र न आनन्दः न सुखं न चिन्तयति प्रकारेण तेभ्यः परैव इयं तावत् अवस्था भवति। अन्तिमाङ्गे समाधौ एव भिक्षुः अर्हत्वनामभाग् भवति। इयम् अवस्थैव पूर्णप्रज्ञावस्था। निर्वाण इत्यादि शब्दैः व्यवहर्तुं शक्यते। इदानीं एते ये विषयाः अधीताः ते एव त्रिरत्ननाम्नापि व्यवह्रियन्ते। इमे ये 8 अङ्गाः सन्ति ते एव त्रिरत्नभागेन बौद्धैः विभज्यन्ते। यथा तावत् त्रिरत्नानि इमानि भवन्ति प्रज्ञा शीलं समाधिरिति। त्रयं तावत् रत्नसंहितं विद्यते। प्रज्ञया कामभव अविद्यानां विनाशः भवति। शीलेन भूतेषु मैत्री दया साधुसङ्गतिः त्याज्यवर्जनादिकं जायते। समाधिना अहिंसा सत्य अस्तेय ब्रह्मचर्यादयः सिद्ध्यन्ति। अष्टाङ्गानां विभागानां विभाजनप्रकारः अनया तालिकया भवद्भिः ज्ञातुं शक्यते। इदानीम् अस्माभिः ये विषयाः अधीताः तेषां सारांशं पश्यामः। सर्वाण्यपि दर्शनानि स्वाधीतुः हिततमप्रतिपादने एव प्रवर्तन्ते इत्यत्र न कश्चित् संशयः। प्रायः प्रत्येकं दर्शनं कस्यचित् धर्मस्यैव समर्थकञ्च भवति। तत्र बौद्धधर्मः स्व अमूल्ययोगदानेन अमूल्यं निधिरेव। अत्र उपदिष्टाः ये अर्थाः स्वयं बुद्धस्य स्वानुभवेन प्रतिष्ठापिताः इत्यत्र न संशयलेशोऽपि। जीवनस्य दुःखमूलत्वादिदर्शनेन जातविरक्त्या वैश्विककरुणा जागरणेन च समनुसृतोऽयं बौद्धदर्शनमार्गः। जगतः याथार्थ्यं दुःखं तद्दोषानुदर्शनञ्च अकारयन् अयं दर्शनमार्गः आत्यन्तिकदुःखनिवृत्तये नूनं प्रवृत्तः इति वक्तुं शक्यते। आर्यसत्यानां स्मरणेन सम्यक् संकल्पादीनाम् अनुष्ठानेन प्रज्ञाशील समाधिरूप त्रिरत्नेन अंकिताः परमनिर्वाणस्वरूपाः सर्वे भूयासुः इति बुद्धस्य आशा इति अस्माभिः ज्ञातुं शक्यते। अतः अस्माभिः अपि अनेन अधीतेन पाठेन अस्माभिः तेनैव रूपेण तावत् यानि आर्यसत्यानि भवन्ति तेषां ज्ञानेन एवं सम्यक् संकल्पः सम्यक् दृष्टिः सम्यक् समाधिपर्यन्ताः ये अङ्गाः भवन्ति तेषाम् अभ्यासेन वयमपि अर्हस्वरूपत्वं प्राप्य परमनिर्वाणस्थितिं प्राप्नुमः इति बुद्धस्य या आशा अस्ति ताम् आशां परिपूरयितुं वयं प्रयतामहे इत्युक्त्वा विरमामि। धन्यवादाः।